मृत्युञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्मं ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणः प्रियः महाक्रमो महाकर्म महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुवेदा वसुप्रदः मनामिः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यजुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नरः गर्वः दर्पदो दृष्टो दुर्धरोधापराजितः विश्वमूर्तिर्महामूर्तिर्देकमूर्तिरमूर्तिवान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकः स वक्तः किं जगत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो पराङ्गश्चन्द्रनाङ्गदी वीरः विषमशून्यो भृतासीरचलश्चरः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृतो सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो धुरिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहो चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदे